Good afternoon, one and all. How are you? You might be fine. And I am also fine. Today, let us discuss Ajanta Napusaka Linga Shabdaha. I have done one for you. After all, I'll read it. While writing, I feel that you must write it. Then it will be easy for you. Let us begin. Jala Shabdaha Akaranta जल शब्द एकवचनम द्विवचनम बहुवचनम जलम जले जलानि जलम जले जलानि प्रथमा द्वितीया सादृशमेव भवति जलेन जलाभ्याम जलैहि जलाय जलाभ्याम जलेभ्यः जलात् जलाभ्याम जलेभ्यः जलस्य जलयोः जलानां जले जलयोः जलेषु हे जल हे जले हे जलानि वन शब्द वनम वने वनानि प्रथमा वनम वने वनानि द्वितीया वनेन वनाभ्यां वनैः तृतीया वनाय वनाभ्यां वनेभ्यः चतुर्थी वनात् वनाभ्यां वनेभ्यः पञ्चमी वनस्य वनयोः वनानां षष्ठी वने वनयोः वनेषु सप्तमी हे वन हे वने हे वनानि इति संबोधन भवतः सर्वे गृहपाठं कृते अहम् अधुना ददामि ज्ञान शब्द आसन शब्द दान नृत्य पर्ण अधुना अहम फल शब्द वदामि पश्यतु फलं फले फलानि फलेन फलाभ्यां फलैहि फलाय फलाभ्यां फलेभ्यः फलात् फलाभ्यां फलेभ्यः फलस्य फलयोः फलानां फले फलयोः फलेषु हे फल हे फले हे फलानि इति संबोधन भय शब्द भयं भये भयानि प्रथमा भयं भवये भयानि द्वितीया भयेन भयाभ्यां भयैः तृतीया भयाय भयाभ्यां भयेभ्यः चतुर्थी भयात् भयाभ्यां भयेभ्यः पञ्चमी भयस्य भययोः भयानां षष्ठी भये भययोः भयेषु सप्तमी हे भय हे भये हे भयानि इति संबोधन अधुना अजन्त नपुसकलिङ्गाः शब्दमध्ये अकारान्त नपुसकलिङ्ग शब्दः समाप्तम् लेट् अस् बिगिन् वित् द न्यू चाप्टर् अजन्त नपुसकलिङ्ग शब्दाः इकारान्त वारी शब्दः एकवचनं द्विवचनं बहुवचनम् अत्र सर्वे विभक्तयः लिखितवती पश्यन्तु वारी अर्थ किमस्ति जल वारी वारिणी वारिणि प्रथमा वारी वारिणि वारिणि द्वितीया वारिणा वारिभ्यां वारिभिः तृतीया वारिणे वारिभ्यां वारिभ्यः चतुर्थी वारिणः वारिभ्यां वारिभ्यः पञ्चमी वारिणः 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 वारिणोः वारिणां षष्ठी वारिणी वारिणोः वारिषु सप्तमी हे वारि हे वारिणि हे वारिणि इति संबोधन अधुना शुचि शब्द पश्यावः शुचि शुचीनि शुचीनि शुचि शुचीनि शुचीनि शुचिना शुचिभ्यां शुचिभिः शुचिने शुचिभ्यां शुचिभ्यः शुचिनः शुचिभ्यां शुचिभ्यः शुचिनः शुचिनोः शुचिनां शुचिनि शुचिनोः शुचिषु हे शुचि हे शुचिनि सुरभि अर्थ सुवासिक भूरि अर्थ पुष्कर सुरभि तथा भूरि गृहपाठ कृते अस्ति ऊकारान्त मधु शब्दः एकवचनं द्विवचनं बहुवचनं मधु मधुनि मधुनि प्रथमा मधु मधुनि मधुनि द्वितीया मधुना मधुभ्यां मधुभिः तृतीया मधुने मधुभ्यां मधुभ्यः चतुर्थी मधुनः मधुभ्यां मधुभ्यः पञ्चमी मधुनः मधुनोः मधुना षष्ठी मधुनि मधुनोः मधुषु सप्तमी हे मधो अथवा हे मधु हे मधुनि हे मधुनि अम्बु शब्दः अम्बु अम्बुनि
Ambuni, Ambu Ambuni, Ambuni, Ambuna, Ambubhyam, Ambubihi, Ambune, Ambubhyam, Ambubhyaha, Ambunaha, Ambubhyam, Ambubhyaha, Ambunaha, Ambunoho, Ambunam, Ambuni, Ambunoho, Ambushu Saptami, He Ambo, Athava He Ambu, He Ambuni, He Ambuni. Aduna Vastu Shabda. Vastu Vastuni Vastuni Vastu Vastuni Vastuni Vastuna Vastubhyam Vastubhihi Tritiya Vastune Vastubhyam Vastubhyah Chaturthi Vastunaha Vastubhyam Vastubhyah Panchami Vastunaha Vastunoho Vastunam Shashti Vastuni Vastunoho Vastushu Saptami He Vasto Athava He Vastu हे वस्तुनि हे वस्तुनि इति संबोधन गृहपाठ कृते पश्यतु वसु शब्द अर्थ धन जानो शब्द अर्थ घुड़गा सानो शब्द अर्थ शिखर शिखर अधुना उकारान्त नपुसकलिंग शब्दाः समाप्तः अजन्त नपुसकलिंगाः लिंग शब्दाः रुकारांत धातृ शब्दः अर्थ संरक्षक एकवचनं द्विवचनं बहुवचनं धातृ धातृणि धातृणि प्रथमा धातृ धातृणि धातृणि द्वितीया धात्रा अथवा धातृणा धातृभ्यां धातृभिः तृतीया धात्रे अथवा धातृणे धातृभ्यां धातृभ्यः चतुर्थी धातुः अथवा धातृणः धातृभ्यां धातृभ्यः पञ्चमी धातुः अथवा धातृणः धातृोः धातृणां षष्ठी सप्तमी पश्यतु धातरी धातृोः धातृषु सप्तमी हे धातृ हे धातृणि हे धातृणि इति संबोधन धातृ शब्द प्रमाणे दातृ शब्द तथा कर्तृ शब्द चालयन्तु अत्र रुकारान्त नपुसकलिंग शब्दाः समाप्त